नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। अयमत्र प्रशान्तः। आदौ प्रमुखाः वार्ताः। भारते कोरोनाबाधितानां संख्या 80 लक्षम् अधिगतं। 24 होराभ्यन्तरे 50,000-सहस्राधिकाः रोगग्रस्ताः अभवन्। 1,70,700 जनाः मृताः च। कालेऽस्मिन् राष्ट्रे रोगविमुक्तिम् अवाप्तानां संख्यायां वर्धना जायते। 67,000-11 लक्षजनाः रोगविमुक्तिं प्राप्तवन्तः। अशेषे विश्वे कोरोनाबाधितानां संख्यायां वर्धना जायते। 1,82,00,000 जनाः एतावत् रोगग्रस्ताः अभवन्। अणुबाधया अनया 7 लक्ष जनानां मृत्युः अभवत्। अमेरिका ब्रजील राष्ट्रद्वयेपि रोगबाधितानां संख्यायां वर्धना भवति। विख्यात बाहुलीनावाचकस्य बालभास्करस्य अपमृत्युविषये केन्द्रीय विचारणा संस्था अन्वेषणम् आरब्धम्। SP नन्दकुमारनायरस्य नेतृत्वे भवति अन्वेषणं। प्राथमिक अन्वेषणप्रतिवेदनं तिरुवनन्तपुरे विद्यमान विशिष्टन्यायालये समर्पयत्। मधुरभाषा संस्कृतं मृदुलभाषा संस्कृतम्। अद्य संस्कृतदिनं। श्रावणमासस्य पूर्णिमा संस्कृतदिनमिति समाचरन्ति भारतीयाः। कोरोना अतिसङ्कटस्थितौ सामाजिकमाध्यमद्वारा संस्कृत अनुरागिभ्यः दिनमिदं समाचरन्ति। वार्ताः विस्तरेण। दक्षिणकर्णाटकस्य प्रथम रैल्वे प्रदर्शनी बुधवासरे उद्घाटयिष्यति। राष्ट्रे विद्यमान रैल्वे शृङ्खलायाः पैतृकं बोधयति प्रदर्शनीयम्। हुब्लीस्थाने समायोजित प्रदर्शिनिः बुधवासरे सन्दर्शकेभ्यः उद्घाटयिष्यते। कर्णाटकराज्यस्य मुख्यमन्त्री BS येदियुरप्पावर्याय कोरोना अणुबाधा स्थिरीकृता। स्वस्य स्वास्थ्यस्थितौ समस्या नास्ति इति अयं ट्विट्टर् माध्यमद्वारा सूचितवान्। अनेन सह सम्पर्कमाचरिताः सर्वे निरीक्षणस्थो भूयात् इति मुख्यमन्त्रिः सूचितवान्। अयं गतदिने राज्यपालं सन्दर्शनमकरोत्। येदियुरप्पायाः पुत्र्यैश्च कोरोना स्थिरीकृता। एतान् मणिपालस्य स्वास्थ्यकेन्द्रे प्रवेशयत्। साम्प्रतं संस्कृतम्। अद्य संस्कृतदिनं। श्रावणपूर्णिमादिनं संस्कृतदिनमिति समाचरन्ति भारतीयाः। श्रावणपूर्णिमायाः पुण्यावसरेऽस्मिन् सर्वेभ्यः दर्शकेभ्यः संस्कृतदिनस्य शुभाशिषः। मधुरभाषा संस्कृतं मृदुलभाषा संस्कृतम्। भारत संस्कृतेः मूलभूताः वेदानां रचना देववाणी इति विस्तृत संस्कृतभाषायां भवति। भारतीय विज्ञानपरम्परायाः संस्कृतिः इयं देववाणीद्वारा अस्मभ्यम् उपलब्धम्। विज्ञानपरम्परायाः मूलभूतांशाः संस्कृतभाषायां विरचित वैदिकग्रन्थानि एव। एतेषु राजनीतिः, प्रपञ्चशास्त्रम्, आर्थिकव्यवस्थाशास्त्रम्, आयुर्वेदं, ज्योतिषं च अन्तर्भूताः सन्ति। विश्वभाषाणां माता इति संस्कृतभाषा मन्यते। 9,900-1,000 भारते संस्कृतदिनाचरणं समारब्धम्। 2000-तमवर्षात् संस्कृतवर्षमिति रूपेण वाजपेयी सर्वकारेण दिनमिदम् आचरितम्। तत्पश्चात् संस्कृतदिनाचरणं संस्कृतवाराचरणमिति रूपेण परिवर्तितम्। भारतस्य जीवनभाषा आसीत् इयं संस्कृतभाषा। भारते विद्यमानेषु भूरिशाः भाषासु संस्कृतपदानां प्रभावं द्रष्टुं शक्यते। नूतनशिक्षानयस्य त्रिभाषापाठ्यपद्धतिषु संस्कृतभाषायै प्राप्तस्वीकारेण देवभाषायै जनकीयता प्राप्स्यति इति चिन्तायां सन्ति संस्कृतभाषाप्रेमिणः। वार्तादलं जनम्। संस्कृतदिनस्य शुभावसरेऽस्मिन् विख्यातसंस्कृतवार्ता प्रवाचकः श्री बलदेवानन्दसागर महोदयः जनं वाहिन्याः वार्ता संस्कृतदर्शकेभ्यः संस्कृतदिनसन्देशं प्रदत्तवान्। संस्कृतदिनस्य शुभावसरेऽस्मिन् विख्यातसंस्कृतवार्ता प्रवाचकः श्री बलदेवानन्दसागर महोदयः जनं वाहिन्याः वार्ता संस्कृतदर्शकेभ्यः संस्कृतदिनसन्देशं प्रदत्तवान्। संस्कृतप्रसारणप्रचारणकार्ये सामाजिकमाध्यमानाम् उपयोगितां च अयं सूचितवान्। केरलराज्ये जनं टीवी इति जनं दृश्यवाहिनी सुबहुकार्यं करोति। संस्कृतभाषया वार्ताप्रसारणं तु भवत्येव, परम् अन्यान् अपि कार्यक्रमान् प्रसारयति। अपि च श्रावणी पर्वणि
संस्कृतदिनाचरणं ये जनाः केरलराज्ये अन्यत्र कुर्वन्ति तेषां वार्ता अपि जनं दृश्यवाहिनी प्रसारयति। भवन्तः सर्वेपि जनं दर्शकाः जानन्ति यत् संस्कृतभाषायाः संस्कृतवाङ्मयस्य कियत् महत्त्वं वर्तते। साम्प्रतम् आर्टिफिशियल् इण्टेलिजेन्स् कंप्यूटर विज्ञानेपि संस्कृतभाषायाः साहाय्येन अनेकानि सॉफ्टवेयर्स् इति उपकरणानि विनिर्मीयन्ते। अत एव संस्कृतभाषायाः प्राचीनम् आधुनिकं च महत्त्वं वर्तते इति महान् हर्षप्रकर्षविषयः। अपि च अवसरेऽस्मिन् संस्कृतदिनं तु आचर्यते एव, परम् अस्माभिः सर्वैरपि संस्कृतानुरागिभिः आवर्षं संस्कृतव्यवहारार्थं प्रयतनीयं, येन समधिकः प्रचारः स्यात् संस्कृतवाङ्मयस्य। भवन्तः सर्वे एतदपि जानन्ति यत् केरलराज्ये संस्कृतलघुचलच्चित्राणि विनिर्मीयन्ते। सद्यः एव अस्माभिः प्रथमस्य संस्कृतगीतसाभिनय चित्रसङ्ग्रहस्य लोकार्पणं विहितमिति। अतएव एतादृशी कार्याणि नूनं संस्कृतप्रचाराय सुबहु महत्त्वं धारयन्ति। प्रशान्त महोदय, अहं भवते अपि च सर्वेभ्यः संस्कृतानुरागिभ्यः सहकर्मिभ्यः भवतः शुभं कामये, शुभकामनाः व्याहरामि। धन्यवादः, नमस्कारः। चलनचित्रम् इति शब्दश्रवणमात्रेण सर्वे कौतूहलं प्राप्नुवन्ति। मनोरञ्जनं, सामूहिकचिन्तनम्, उपदेशप्रदं, देशभक्तिः, यथार्थजीवनमौल्यम् इत्यादीनि महत्त्वपूर्णतत्त्वानि प्रतिपादयितुं चलनचित्रम् एकम् अमूल्यं साधनम् अस्ति। चलनचित्रस्य प्रपञ्चे संस्कृतभाषायाः योगदानं कीदृशम् इति पश्यामः। भारतीयचलच्चित्रजगति संस्कृतचलच्चित्रस्यापि स्थानम् अस्ति इति सन्तोषस्य विषयः। संस्कृतचलच्चित्रस्य विषये अत्र प्रस्तूयते ननु। विश्वस्य आदिमं संस्कृतचलच्चित्रम् आदिशङ्कराचार्यः। अस्य चलच्चित्रस्य निर्देशकः जी.वी. अय्यर् वर्यः। 1983 वर्षे इदं चलच्चित्रं रसिकान् प्रोत्साहितुं प्रकाशितम्। अस्य चलच्चित्रस्य सङ्गीतनिर्देशकः आसीत् शास्त्रीयसङ्गीतकोविदः बालमुरलीकृष्णमहोदयः। भगवद्गीता इति नाम्ना आगतमस्ति द्वितीयं संस्कृतचलच्चित्रम्। अस्य चलच्चित्रस्यापि निर्देशकः जी.वी. अय्यर् वर्यः एव। अस्य चलच्चित्रस्य उन्मोचनं 1993 संवत्सरे अभवत्। बालमुरलीकृष्णमहोदयः एव अस्य चलच्चित्रस्यापि सङ्गीतनिर्देशनं कृतवान्। भगवद्गीतायाः सन्देशः अत्र विविधचलच्चित्रकौशलेन जनमानसं प्रापितम्। तृतीयं संस्कृतचलच्चित्रमस्ति प्रियमानसम्। चलच्चित्रस्य निर्देशकः विनोद् मन्करा वर्यः। कवि उण्णय्य वार्य इत्येतेषां जीवनचरित्रम् आधारीकृत्य इदं चलच्चित्रं 2015 वर्षे प्रकाशितम्। जी प्रभायाः निर्देशने इष्टिः इति नाम्ना चतुर्थं संस्कृतचलच्चित्रं 2016 संवत्सरे बृहत्प्रदर्शिकजवनिकायां प्रकाशितम्। कैदपुरं दामोदरं वर्यः अस्य चलच्चित्रस्य सङ्गीतनिर्देशनं कृतवान्। सामूहिकविषयम् आधारीकृत्य निर्दिष्टं प्रथमं चलच्चित्रमस्ति इष्टिः। दाम्पत्यजीवनस्य अमूल्यं तत्त्वं प्रतिपादितुम् आगतं चलच्चित्रमस्ति सूर्यकान्तः। एस् सुरेन्द्रन् वर्यस्य निर्देशने 2017 वर्षे चित्रमन्दिरे प्रदर्शितम्। चलच्चित्रस्य सङ्गीतनिर्देशकः आसीत् रमेश नारायण वर्यः। 2017 समागतं द्वितीयं संस्कृतचलच्चित्रमस्ति अनुरक्तिः। अस्य चलच्चित्रस्य निर्देशकः आसीत् पी.के. अशोकन् वर्यः। कूडियाट्टनर्तक्यः सह गुरोः पुत्रस्य प्रणयकथा आसीत् चलच्चित्रस्य कथावस्तु। अस्मिन् चलच्चित्रे त्रिपरिमाणतन्त्रांशत्वेन एकं गीतं चित्रीकरणं कृतमासीत्। जीवद्रेखा चित्रमाध्यमेन निर्मितं प्रप्रथमं चलच्चित्रमस्ति पुण्यकोटिः। कर्णाटकराज्यस्य जनपदगीतमाधृत्य एकसत्यसन्धगोः कथा अस्ति चित्रस्य मूलवस्तु। निर्देशकः रविशङ्करवेङ्कटेश्वरन् वर्यः। तदा निर्मिता आसीत् सिन्धु एस्.के. इसैज्ञानी इळयराजा वर्यः सङ्गीतनिर्देशनं कृतवान्। 2020 वर्षे मार्च् मासे इदम् अहबालवृद्धं मनोरञ्जितुं प्रदर्शितम्। नमो इति चलच्चित्रं 2020 वर्षे सेप्टेम्बर् मासे मोचनं भवितुं सिद्धमस्ति। विजीष्मणिवर्यस्य निर्देशने अनूप् जलोटा वर्यस्य सङ्गीते श्रीकृष्णकुचेलयोः मैत्री सन्दर्शितुं जनाः कौतूहलेन प्रतीक्षमाणाः सन्ति।
इतोपि चलच्चित्राणां संस्कृते प्रकाशनं भवेत् इति आशया विरम्यते। धन्यवादः। अस्यां सञ्चारनिरोधवेलायां विभिन्नरीत्या संस्कृतदिनस्य आयोजनं करोति आकुलं केन्द्रीयविद्यालयः। सञ्चारनिरोधकारणात् विद्यालयं न प्रचलन्ति। स्वगृहेषु स्थित्वा विद्यालयस्य प्राचार्यः, शिक्षकाः, छात्राः च संस्कृतदिनोत्सवस्य भागं स्वीकुर्वन्तः सन्ति। अम्बायाः पञ्चपुत्रा पञ्चमप्रियो हि कुञ्जुरेव शर्करां विक्रीय प्राटकुञ्जु शर्करकुञ्जुरित्याख्यातुः नौकायां शर्करस्यूतं नीत्वा नौकामचालयत् अग्रे कुञ्जु। आकुलं केन्द्रीय विद्यालयस्य छात्राः स्वाभिरुच्यनुसारं संस्कृते शिशुगीतानि, गीतानि, श्लोकोच्चारणं, कथाकथनं, भाषाणाम् इत्यादिषु विविधेषु कार्यक्रमेषु भागं गृहीतवन्तः। विद्यालयस्य संस्कृताध्यापकेन श्री शिवकुमार महोदयेन एव अस्य समायोजनं विहितं। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः इति भवेत् अस्य संस्कृतदिनस्य ध्येयवाक्यं, प्रार्थना च इति संस्कृताध्यापकः श्री शिवकुमारः अवदत्। मधुरं खादसि नो ताता अमृतं वक्षे नो ताता मुखं दिशते हा हा हा। सर्वेभ्यः संस्कृतदिनस्य शुभकामनाः। विद्यालयस्य प्राचार्यः श्री कुमार मोहन महोदयः प्रथमं सर्वेभ्यः संस्कृतभाषायां शुभाशंसां प्रायच्छत्। तदनु विद्यालयस्य प्रधानाध्यापिका, अन्ये शिक्षकाः च संस्कृतभाषायामेव छात्रेभ्यः शुभकामनाः प्रायच्छन्। सर्वानपि स्वाध्यापकान् संस्कृते भाषमाणान् वीक्ष्य छात्राः आनन्दमनुभूतवन्तः। मधुरं खादसि नो ताता अमृतं वक्षे नो ताता मुखं। वार्तादलं जनम्। गुरुवायूर परिसरे विद्यमान संस्कृत अकादमी संस्थायाः संस्कृतदिनाचरणं सगौरवम् अकरोत्। संस्कृतसप्ताहाचरणस्य उद्घाटनं डॉक्टर बलदेवानन्दसागरमहाशयः फेस्बुक् पुटद्वारा कृतवान्। संस्कृतचलनचित्रस्य निर्देशकः विजेश्मणिः कार्यक्रमेऽस्मिन् समादरत्। आगामिनि दिवसेषु विभिन्नेषु विषयेषु भाषणकार्यक्रमाः भविष्यन्ति। संस्कृतवाराचरणस्य भागतया शिशुभ्यः वाल्मीकिरामायणमधिकृत्य स्पर्धाः तथा इतराः संस्कृतसम्बन्धिस्पर्धाः अपि सञ्चालयिष्यते। विश्वसंस्कृतप्रतिष्ठानस्य नेतृत्वे वर्षस्य अस्य संस्कृतसमाचरणस्य उद्घाटनम् अभवत्। एडक्काड राजन् नम्ब्यार महाशयस्य साध्यक्षत्वे प्रवृत्ते समावेशे विख्यातवार्ता प्रवाचकः श्री बलदेवानन्दसागरः उद्घाटनम् अकरोत्। कार्यक्रमेऽस्मिन् कोळत्तूर् अद्वैताश्रमस्य मठाधीशः चिदानन्दपुरीस्वामी मुख्यभाषणं कृतवान्। संस्कृतसप्ताह समाचरणस्य भागतया भविष्यमान वैखरी नामक संस्कृतभाषणशृङ्खलायाः उद्घाटनं सम्बोध् फौण्डेशन् आचार्यः स्वामी आत्मानन्द सरस्वत्या अकरोत्। डॉक्टर पी गंगाधरः, पा नन्दकुमार प्रभृति अनेकाः विद्वांसाः कार्यक्रमेऽस्मिन् भागभाजम् अकुर्वन्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् वन्दे गुरुपरम्पराम्। स्वागतम् अत्र भवतां सर्वेषामपि महतां संस्कृतानुरागिणां, संस्कृतविदुषां, संस्कृतकर्मिणां च शुभेऽस्मिन् दिने यदा वयं संस्कृतसप्ताहस्य आरम्भं कुर्मः। वार्ता संस्कृतम् अत्र सम्पद्यते।